भवतां टीवी कृष्णन् नागतः इदानीं नागतः। ओम विष्णु वासुकिरीटाङ्गदवलययुगाकल्पहारोदरां ह्रीं श्रोणीमणिमुकुटमहाकुण्डलामण्डिताङ्गं कस्तूर्गतशङ्खचक्राम्बुजगदमुमलं पीतकौशेयवासो विद्युद्भाभासमानन्दनिकरसदृशं पद्महंस्तं नमामि। दिवाकर जी सन्ति? जी स्वामी चरणं तस्मै प्रणम्य। आयुर्वेदसंहिता पुस्तकं ग्रन्थः वर्तते भवतां? ग्रन्थः न वर्तते स्वामी चरणं। कः वर्तते? कः ग्रन्थः वर्तते? श्रीनेत्रतन्त्रम् अस्ति। नेत्रतन्त्रं मध्ये ओम धवलनलिनराजति चन्द्रमध्ये निषण्णं करधरधरपाशं साभयं साङ्कुशं च मंशुसंवादयन्तं गलदमृतरसार्द्रं चन्द्रभग्न्यरगनेत्रं स्वकरगलितमुद्रावेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। द्वारेशा नवरन्ध्रगाहृदयगो वास्तुर्गणेशो मनः शब्दाद्या गुरवः समीरदशकं त्वाधारशक्त्यात्मकं चिद्देवोऽथ विमर्शशक्तिसहितः षड्गुण्यमङ्गावली लोकेशाः करणानि यस्य महिमा तं नेत्रनाथं नुमः। प्रथमस्य अवतरणिका जाता प्रथमश्लोकस्य ग्रन्थावतारः तत्र चक्षुगोलकानाम् अम्मयत्वात् ततः कालाग्निरुद्रस्य उत्पत्तिः कथं भवति संस्थितीकृत्य प्राधान्यात् अपतत्वात् संहारतत्त्वं संहारकरः कालाग्निरुद्रः कथम् उदयति इत्यस्य व्याख्यानं जातम्। पठ्यताम्। द्वाविंशतमः श्लोकः पठ्यते। यस्वरूपं निजं शुद्धं व्यापकं सर्वतोमुखम् यत्स्वरूपं निजं शुद्धं व्यापकं सर्वतोमुखं सर्वभूतान्तरावस्थं सर्वप्राणीषु जीवनं योगगम्यं दुरासादं दुष्प्रापमकृतात्मभिः स्वं स्ववीर्यं स्वसंवेद्यं ममैव परमं पदं तद्वीर्यं सर्ववीर्याणां तद्वै बलवतां बलं तदोजश्चौजसां सर्वं शाश्वतं यचलं ध्रुवम्। अस्य ग्रन्थस्य नाम वर्तते नेत्रतन्त्रम्। तत् नेत्रतत्त्वाविधायित्वात् नेत्रतत्त्वं पुरा प्रोक्तं यत् नेत्रं ज्ञानेच्छा क्रिया त्रिदेव सृष्टिसंहार इत्यादि समन्वयेन नेत्रत्रयं यत् प्रोक्तं तस्य सम्बन्धात् नेत्रतन्त्रम् अस्य नाम प्रतिज्ञातं तस्य व्याख्यानं भवति। यत् नेत्रतत्त्वं कीदृशं स्वं स्ववीर्यं स्वसंवेद्यं ममैव परमं पदं तत् नेत्रतत्त्वं ममैव परमं पदं निजं शुद्धं व्यापकं सर्वतोमुखं सर्वभूतान्तरस्थं सर्वप्राणिषु जीवनं योगगम्यं दुरासादं दुष्प्रापम् अकृतात्मभिः अपुण्यवतां कृते दुष्प्राप्यं स्वशक्तिरूपम् ओजः रूपं स्वसंवेद्यं स्वयं ज्ञातुं शक्यते। इदन्तया यस्य ज्ञानं न भवति तत् ममैव परमं पदं तद्वीर्यं सर्ववीर्याणां सर्वविधानां वीर्याणां शक्तीनाम् अस्यैव वीर्यत्वम् प्राकाशम् इति अग्रे पठ्यते।
रुष्मेव विज्ञेया रश्मिरूपा रवेरिवः सर्वस्य जगतो वापि स्वाशक्तिः कारणात्मिका स्वकीयं रूपं सर्वज्ञादि। यत् प्रोक्तं जी तावत् स्वरूपं ममैव रूपं तदनन्तरं मम शक्तिः कीदृशी तस्य सा ममेच्छा पराशक्तिः जी शक्तियुक्ता स्वभावजा सा पराशक्ति कीदृशी अस्याः शक्तेः वर्णनम् अग्रे वदति वनेरूष्मैव इत्यादि जी सर्वज्ञादिगुणास्तत्र सर्वज्ञादिगुणास्तत्र व्यक्ता व्यक्ताश्च संस्थिताः सैवेच्छा ज्ञानरूपा च क्रियादिगुणविस्तृता ज्ञानादिषड्गुणा ये ते तत्रस्था प्रभवन्ति हि सा वै महाक्रियारूपा संस्थितैका क्रियामतः अणिमादिगुणा नष्टौ करोति विकरोति सा एवं ममेच्छा ज्ञानाख्या क्रियाख्या शक्तिरुच्यते सूर्याचन्द्रमसौ वह्निस्त्रिधामः परिकल्पना त्रिनेत्रकल्पना मह्यं तदर्थमिह दृश्यते दहनाप्यायने तेन प्राकाश्यं विदधाम्यहम्। तेन त्रिनेत्रकल्पनया जी यद् निजात्मीयं विशेषानुपादानात् प्रमेय प्रमाण प्रमातरूपस्य विश्वस्य स्वरूपम् आत्मीयो यश्चिदात्मा अशेष व्यवस्था हेतुः स्वभावत एव दुःखं व्यापकं स्वविद्धौ विश्वोद्भासकम् अपि न विश्वेनाच्छादितं दर्पणवत् जी यतः स्वभित्तौ दर्पणस्थानीये स्वस्मिन् स्वभित्तौ अस्मिन् अस्य व्याख्यानं जातम् एकवारं महार्थमञ्जर्यां जी हन्तमुखं प्रतिबिम्बति दर्पणं तस्मिन् अस्य व्याख्या विश्वेन आच्छादितं न विश्वेनाच्छादितं दर्पणवत् सर्वतोमुखानि प्रसरन्त्यः शक्तयोऽपि सर्वाणि च नीलसुखादिज्ञानानि न विश्वेन आच्छादितं यथा दर्पणः दर्पणे प्रतिबिम्बात् न आच्छाद्यते सर्वं दर्पणे अन्तर्भूतं भवति तद्वत् विश्वं स्वभित्तौ दर्पणस्थानीये स्वभित्तौ विश्वोद्भासकम् अपि विश्वेन न आच्छादितं दर्पणवत् तथा दर्पणादौ प्रतिबिम्बितेन दर्पणस्य आच्छादनं न भवति सर्वतोमुखानि प्रसरन्त्यः शक्तौ अस्य सर्वाणि नीलसुखादिज्ञानानि शैवीमुखमिह उच्यते सर्वतो दर्पणवत् सर्वतोमुखानि प्रसरन्त्यः शक्तयो यस्य सर्वाणि च नीलसुखादिज्ञानानि इति स्थित्या मुखानि प्राप्त्युपायाः यस्य सर्वेण च रूपेण प्रधानं सर्वेषां स्थावरादिब्रह्मान्तानां भूतानाम् अन्तरवस्थाम् अहन्तारूपतया स्फुरत् नीलसुखादिज्ञानं यद्भवति सर्वाणि मुखादीनां प्राप्त्युपायाः यस्य सर्वेण च शैवी मुखं भवति उपलब्धिस्थानं प्राप्त्युपायः जी मुखानि प्राप्त्युपाया यस्य सर्वेषां च रूपेण प्रधानं सर्वेषां स्थावरादिब्रह्मान्तानां भूतानाम् अन्तरवस्थामहन्तारूपतया स्फुरत् सर्वेषु प्राणिषु अभिव्यक्त प्राणादिरूपेषु जीवनं प्राक् संवित् प्राणे परिणता इति स्थित्या ये पुरा यः संवित् भवति सा एव प्राणादिरूपेण परिणमति इति स्थित्या गृहीतप्राणादिसंवित् संवित् एव आश्यानतां प्राप्ताः स्थौल्यं गताः प्राणशब्दवाच्या भवति अतः योगेन प्राणादिप्रमात्रता प्रशमनेन सम्यक् दुःखेन आसादनीयम् योगिना अत्र योगद्वारा यद्भवति तत्र योगिनां योगेन गम्यं योगेन दुष्प्राप्यं योगेन गम्यं प्राणादिप्रमात्रता प्रशमनेन गम्यं प्राणादीनां यत् प्रमात्रत्वं भवति तस्य प्रशमनं प्राणं संविधि प्रविलाप्य प्रशमनं प्रशामयित्वा प्राणायामादिभिः गम्यते दुःखेन आसादने तत् महत्कष्टं न चैतदप्रसन्नेन शङ्करेण उपलभ्यते तत्र असुतृपयोगिनाम् उभयतोऽप्यसुखं भवतः
अनपगतान्तकादनधिरूढपदाद्भवतः इति गीता भागवते वर्तते वेदस्तुतौ तद्वत् इहापि वर्तते न च एतदप्रसन्नेन शङ्करेण उपलभ्यते केवलं प्राणशक्तिनिरोधेन यद्वा प्राणस्य प्रशमः महत् कष्टं भवति न वा प्राणायामः महत् कष्टं भवति कुम्भकादिकं तु तत् जी कुम्भकादिभिः अपि महता कष्टेन लभ्यते यद्वा कुम्भकादि प्राणायामादि कष्टेन लभ्यते प्राणस्य प्रशमनरूपेण किन्तु शङ्करेण अप्रसन्नेन यावत् शिवस्य अनुग्रहः न भवति तावत् तद्रूपम् अर्थात् सर्वादौ यत् नेत्रतत्त्वं प्रोक्तं तदनन्तरं भगवतः तद्ममैव स्वरूपं यत् प्रोक्तं तदनन्तरं ईदृशी मम शक्तिः इति श्लोकत्रयेभ्यः यत् शक्तिरूपं निरूपितं तत् केवलं शङ्करेण प्रसन्नेन उपलभ्यते इति नीत्या शक्तिपातवत एव उपदेशगम्यं दुःखेन च प्राप्यते। तो उपदेशेन ये शङ्करस्य अप्रसन्नेन अर्थात् शङ्करस्य प्रसादः किं शक्तिपात एव शक्तिपातरूप अनुग्रहेण एव कश्चित् एवम् अधिगन्तुं शक्नोति। दुःखेन च प्राप्यते कथचित् उपलब्धेऽपि वासना न प्रजायते। एवं कथञ्चित् अन्येन अपश्चिमजन्मभिः युक्तैः न तु अनिश्चितं मतिभिः प्राप्यं कैश्चित् कथञ्चित् उपलब्धेऽपि ये शक्तिपात उपदेशद्वारा एव अस्य प्राप्तिर्भवति संवित् ये नेतृतत्त्वस्य स्वस्य आत्मनश्चित् प्रकाशस्य स्वं रूपं विश्वं निर्मातृ विमर्श शक्त्यात्मकं फलं यत् श्रीकालीकुलं तस्य देवादिदेवस्य परबोधस्वरूपिणः विमर्शः परमाशक्तिः सर्वज्ञा ज्ञानशालिनी तस्य आदिदेवस्य परप्रबोधरूपिणः देवाधिदेवस्य या परमाशक्तिः भवति सर्वज्ञकल्पः सर्वज्ञा ज्ञानशालिनी यस्य वयं परात्रिषिका इत्यादि यस्य विस्तरः अस्माभिः अधिगतं सा शक्तिः स्वसंवेद्यं स्वप्रकाशं ममैव इति ममोपाते मम उमापतेः परममेव पदं तत् ममैव परमं पदम् इति अस्य एतावता अस्य व्याख्यानम्। एवकारो भिन्नक्रमः एवक्रमः परममेव पदं परम एवकारेण भिन्नक्रमः निर्दिश्यते। विचित्राणां मंत्रमुद्रादि सर्ववीर्याणामपि वीर्यं बलवतां पवनादीनां तदैव बलं सर्वोजसां सर्वोजः शक्याशक्यपरामर्शपक्षेण अपेक्ष्य प्रवर्तनं तेज इत्युदितं सद्भिः संवेदनभस्यतः तच्च सर्वं विश्वात्मकं शाश्वतम् अविवर्तं अचलम् अपरिणामी ध्रुवं नित्यं यद् पुरा मम पदं ममैव पदं यत् पुरा प्रोक्तं तत् नित्यं सत् इति स इति यदेवं भूतं वीर्यं मम संबंधिनी पराशक्तिः इच्छारूपतां प्राप्ता कीदृक् इच्छा स्वभावजा सहजा शक्ति युक्ता गर्भीकृत अशेष विश्वशक्त्या भेद विमर्श इति यावत् तादृशीं इच्छाशक्ति रूपां प्राप्ता या ममैव इच्छा पराशक्तिः यथा श्रीपूर्वे यस्य विस्तरः वर्तते या सा शक्तिर्जगद्धातुः कथिता समवायिनी इच्छात्वं तस्य सा देवी सिसृक्षोः प्रतिपद्यते। मालिनी विजये अस्य विस्तरः वर्तते इत्यादि स्वभावजा इति स्फुटयति वह्नेरुष्मैव रवेः रश्मिरूपैव स इति शक्तियुक्ता इति च व्यनक्ति। स्वभावजातः ये स्वभावतः यत् उत्पन्नं यथा वह्नेर उष्णता और रवेः रश्मिरूपता तत् स्वभावतः एव भवति तस्य पश्चात् कश्चित् आधानं विकासः उत्पत्तिर्वा न भवति। एवमेव सा मम शक्तिः परमेश्वरसम्बन्धिनी शक्तिः पराशक्तिः इच्छात्मिका या पराशक्तिः भवति सा स्वभावभूता दैवस्य एष स्वभावोऽयम् आप्तकामस्य का स्पृहा न तु व्यतिरिक्ता। सर्वज्ञेति
सर्वज्ञत्वादयो ये गुणाः तेपि तत्र प्रथमे इच्छायां व्यक्ता व्यक्ता इत्यादि सूत्रितरूपाः स्थिताः। सर्वज्ञत्वादयो ये गुणाः कति सन्ति भवतः? सर्वज्ञत्वं, नित्यतृप्तत्वम्, अनादिबोधित्वं, नित्यमलुदृक्शक्ति धामत्वं, स्वातंत्र्यम और आनंद्यम। स्वातंत्र्यम तो एतेषां गुणानां तेपि तत्र प्रथमे इच्छायां व्यक्ता व्यक्ता इत्यासूत्रितरूपा स्थिता। प्रथम इच्छायां ये स्वेच्छाया प्रथमा त्रुटिः। ये दिवाकर जी अत्र आसन् किं शिवदृष्टि इत्यस्य जी शिवदृष्टि जी जी स्वामी जी। इच्छाया प्रथमा त्रुटिः ज्ञानेच्छा क्रिया इत्यादीनाम् ऐकलौल्यतां तत्र भवति। जी तत्र सर्वज्ञः नाम ज्ञानेच्छा क्रिया इत्यादीनां तद्वत् यः अपि योजनीयं। न तु व्यतिरिक्ता सर्वज्ञ इति प्रथमे इच्छायां व्यक्ता अव्यक्ता इत्यासूत्रितरूपा स्थिता। व्यक्ता भवति तदनन्तरं पूर्वम् अव्यक्तरूपेण शक्तिमता अभेदभावात्मका भवन्ति। सैव इच्छा इति इच्छाशक्तिरेव। एवमेतद्दिति ज्ञेयं नान्यथेति सुनिश्चितं ज्ञापयन्ति जगत्यत्र ज्ञानशक्तिर्निगद्यते इत्यादीनां ज्ञानेच्छा ज्ञानक्रिया इत्यादीनाम् एकं कृत्वा मालिनी विजय तंत्ररीत्या अस्य व्याख्यानं भवति। यथा एवमेतदिति ज्ञेयं नान्यथेति सुनिश्चितं। ज्ञानं द्विविधं भवति। घटः घटज्ञानं भवति, तद्घटः तद्घटः। एकं घटं ज्ञानं भवति। पुरोवर्ती कश्चित् मृदुबुद्ध्याकारः कर्परद्वय निर्मितः घट इति घटं भवति। अयं घटः इति ज्ञानं भवति। तद्घटः जी तद्घटः। द्वितीयं सुनिश्चितं ज्ञानं भवति। तद्घटः यद् भार्ष्टादौ यद्घटः अस्माभिः स्थापितं जी तदेव घटः, स एव घटः पुरोवर्ती। ईदृशं ज्ञानं यया शक्त्या भवति सा ज्ञानशक्तिः। शोभनम्? जी जी स्वामी जी। इति पूर्वोक्तनीत्या ज्ञानशक्तित्वम् आपाद्य एवं भूतविदं वस्तु भवतु इति यदा पुनः जाता तदैव तद्वत् तद्वत् कुर्वती अत्र क्रिया उच्यते। तो एवं भूतं ज्ञानं भवति इत्थं नान्यथा इति सुनिश्चितम्। अन्यत् नास्ति इति ज्ञानशक्ति। एवं भूतविदं वस्तु भवतु इति यदा पुनः जाता तदनन्तरम् इदं वस्तुः एवं भूतं भवतु इति ईदृशी यत् यदानीं प्रतीतिः तदैव तद्वत् कुर्वती अत्र क्रिया उच्यते। आदौ यत्किमपि गमनादिक्रियासु एवं गमनं स्यात् तत्र ज्ञानपूर्वकम् एव क्रिया भवति। जी ज्ञानजन्या भवेत् इच्छा, इच्छाजन्या क्रिया भवेत् इत्यस्य मीमांसा इति स्थित्याः तद्वत् कुर्वती अत्र क्रिया उच्यते। अत्र नाम संभवतया अस्मिन् प्रसङ्गविशेषे मालिनी विजयोत्तरतन्त्रे तन्त्ररीत्ये अत्र नाम अस्मिन् शासने त्रिकशास्त्रे तस्य नाम क्रिया भवति। इति स्थित्या क्रियाशक्तिः सम्पन्ना कीदृशी कीदृशैर्गुणैः विस्तृता गुणैर्विस्तृता निशेषैः कार्यैः धर्मरूपैर्वैतत्यं प्राप्ता। तो सा क्रियाशक्तिः कथं विस्तृता? कीदृशैः गुणैः विस्तृताः? कार्यैः धर्मरूपैर्वैतत्यं विस्तारं दैर्घ्यं प्राप्ताः ज्ञानादिति। ये जी ज्ञानात् पूर्वम् इच्छायाम् आसूत्रितकल्पा यादृशी इच्छा पूर्वमेव यासा शक्तिर्जगद्धातुः कथिता समवायिनी इच्छात्मं तस्य सा देवी ससृक्षोः प्रतिपद्यते इति जगद्धातुः या समवायिनी शक्तिः कथिता सृक्षोः जगद्धातुः या शक्तिः भवति तस्याः इच्छात्वम् इति उक्तम्। एवम् इच्छा ज्ञानक्रिया इति परिभाष्य तदनन्तरं येषाम् अन्योन्य उपकारित्वं सहकारित्वं कथं भवति इति अत्र अस्मिन् परिच्छेदे उच्यते। उक्ता सर्वज्ञत्वादयः ते तत्र क्रियाशक्तौ स्थिताः
तो ज्ञान इच्छा क्रिया इत्यादीनां ये अस्मिन्नपि आसीत् वर्णनं कस्मिन् षट्त्रिंशत् तत्त्वसन्धोहे ज्ञानशक्तिः ज्ञान क्रियाशक्ति इच्छाशक्तिर्भवति ईश्वर क्रियाशक्तिः ईश्वरपदे ज्ञानशक्तिः सदाशिवपदे और इच्छाशक्तिः शिवपदे यदा शक्तिरेव इच्छादि आकारेण शिवे निवसन्ति कीति यतएव मतो मुक्तं युक्तमुक्तं प्रकार प्राक् व्यक्ताव्यक्ता इति सैव महाक्रिया इति ईश्वर भट्टारकात्मा क्रियाशक्ति रूपा सैव क्रिया ये मनसि स्थापनीयं स्वयं अध्येयम् ईश्वर संबंधिनी क्रिया भवति सदाशिव संबंधिनी ज्ञान शक्ति भवति और इच्छा शक्ति भवति परमेश्वर साक्षात शिव संबंधी एवं मुक्त नीत्या मम शक्ति स्वातंत्र रूपा इच्छाद्या स्वातंत्र शक्ति भवति इच्छादि त्रयात्मा उच्यते ये परमेश्वर से या स्वातंत्र शक्ति सा इच्छादि त्रयात्मा उच्यते सूर्येति इच्छादि शक्ति त्रय एवं मध्य दक्षिण वाम मार्गेषु वन्य सूर्य सोम कल्पना अंतर्बहिर्पचेत इच्छादि शक्ति स्पार रूपा एव सूर्यादयः सूर्यः यत्पुरा तत्र प्रोक्तं सूर्य वह्नि सूर्य सोम इत्यादि या कल्पना भवति सा कल्पना एव इच्छाशक्तेः स्पारः विस्तारः ज्ञानशक्तिः प्रभुरेषा तपत्यादित्य विग्रह तपते चंद्र रूपेण क्रियाशक्तिः एवं ये स्वच्छंद तंत्र एवं लिखितम् त्रिनेत्र इति मह्यम मदाकृति व्यक्ते त्रिनेत्र कल्पना नेत्रोन्मीलन इह दृश्यते त्रिनेत्र कल्पना नेत्रत्रयाणाम् उन्मीलनं ज्ञानेच्छा क्रिया इति त्रिनेत्रस्य उन्मीलनं दृश्यते सापि तदर्थम् इति निर्णीत धामत्रय अधिष्ठातृशक्तित्रय अभिव्यक्तये तो तत् उन्मीलनं किमर्थं भवति निर्णीत धामत्रय यत्पुरा धामत्रय इत्यादि धामत्रय इति द्विधा अर्थः भवति धामत्रय शरीर इत्यादि शरीर प्राण बुद्धि इत्यादि अर्थः कैश्चित् कृतं पुरा अस्मिन् आगतः धामत्रय इति जागरादि अवस्थात्रयाणाम् एव तावत् धामपदे निर्देशः भवति धामत्रयाणाम् अधिष्ठातृशक्तित्रया अभिव्यक्यते उक्तं भारतेऽपि त्रिस्रो दिव्यो यदा चैनं नित्यमेवाभ्युपासते त्र्यंबकस्तु तदा ज्ञेयः श्रीमद् महाभारते एवं लिखितं यत् त्रिस्रो दिव्यो यदा चैनं नित्यमेवाभ्युपासते त्रिस्रो दिव्य महालक्ष्मी महाकाली महासरस्वती यद्वा कामेश्वरी वज्रेश्वरी भगमालिनी यद्वा त्रिपुरा त्रिस्रो देव्यः प्रमात्र प्रमाण परा अपर परापरा परात्परा इति रूप्या यदा च एनं नित्यम् एव उपासते एनं परमेश्वरं तर्हि एव स अस्य नाम त्र्यंबकम् इति भवति त्र्यंबकः दहनेति यत एवं परममेव धामोक्तयुक्त्या नेत्ररूपं येन कालकाम दाह जगद आप्यायन प्रकाशनादि यत् करोमि तत् युक्तमेव सर्वशक्तेः चिद्धाम्नः किमसाध्यम् इति यावत् अग्रिमे श्लोके तत् अनेन सर्वशक्तेः चिद्धाम्नः यः सर्वशक्तिरूपः और चित् चैतन्यमयः चिदानन्दाकारः तस्य किम् असाध्यम् अर्थात किमपि असाध्यं नास्ति इति अग्रिमे अस्य श्लोकार्धे श्लोकस्य उत्तरार्धे वदति सृष्टिं स्थितिं संहृतिं च त्रितनुर्विदधाम्यहम् त्रितनुर्विदधाम्यहम् अग्रिमं पठ्यताम् अच्छा अस्य व्याख्या क्रियते तिस्रो ब्रह्मविष्णुरुद्रास्तनवो यस्य सोऽहम् एक एव चिन्मयः क्रमेण सृष्ट्यादि करोमि अथ च गृहीत अनाश्रित सदाशिवेश्वर मूर्तिः स्वाधार अध्वविषये सृष्ट्यादि रूपं चकारात् विलयानुग्रहौ चेति पंचकृत्यादि अहम् एव एकः करोमि न तु मद् व्यतिरिक्तास्ते केचन एवं ईदृशं
स्पष्टम अक्षरार्थम परित्यज्य ये ब्रह्मादि अधिष्ठानेन भगवतः सृष्ट्यादिकृतत्वम् आहुः ते भ्रान्ता एव। तो ब्रह्मादि ब्रह्मणः जगत्कर्तृत्वं ये ही सूचितं ते अहमेव करोमि इति भगवान् परमेश्वरः पंचकृत्य परायण अहमेव एकः पंचसु कृत्यसु कृत्येषु पंचसु कृत्येषु पंचकृत्यानां कर्ता अहम् एक एव। तत्र येषां स्वातन्त्र्यमपि जी न भवति, ब्रह्मादीनामपि येषाम् अधिष्ठातृत्वेन जगज्जन्मादिकं न सिद्ध्यन्ति इति पश्चातनेन इमे निरस्ताः ये सृष्ट्यादि कृतत्वं ब्रह्मादि अधिष्ठानेन एव भवन्ति ते निरस्ताः, ते भ्रान्ताः। तस्यैकस्य शिवस्य मायिकगुणपूर्वासि भेदां परां विश्वोत्पत्त्यवनक्षय क्षमतमां मूर्तित्रयीं तां नुमः। ये मूर्तित्रयी एकस्य शिवस्य एव जी इत्येव अत्र अभिप्रेतं। ब्रह्मादि अधिष्ठानेन भगवतः सृष्ट्यादिकृत्वं तत् अनेन असत्कृतं। तद्वीर्यापूरितं सर्वं तद्वीर्यापूरितं सर्वं मम तेजोपबृंहितम् इच्छा ज्ञान क्रिया रूपम नेत्रामृतमनुत्तमम्। नेत्र तत्व नेत्र रूप नेत्रनाथः यद् वर्तते अमृतरूपं नेत्रनाथः अनुत्तमं नेत्रनाथः स कीदृशः ज्ञानेच्छा क्रियारूपं पुनः कीदृशं मम तेजोपबृंहितं। मम तेजः पुरा व्याख्यातम् अग्नि सूर्य चंद्रमा रूपं मम तेजं तेन उपबृंहितं। तद्वीर्य आपूरितं ते तस्य ओजसा शक्त्या सर्वं यत्किमपि जगति विद्यते सर्वम् इति पदेन आगमिकाः केवलं षडध्वात्मकं यद्वा षट्त्रिंशत् तत्त्वात्मकं प्रपञ्चम् इच्छन्ति। तत्सर्वं तेनैव व्याप्तं। तेन प्रोक्त स्वातन्त्र्यशक्त्यात्मना परमेश्वरस्य वीर्येण आपूरितं यन्मदीयं चित्प्रकाशात्मोपबृंहितं व्यापकम् आप्यायादिकारी च तेजः। आप्याया इत्यनेन दहनम् अपि, दहनम् आप्यायनम् और पुनः सकलीकरणम् अपि एकं कृत्यं भवति। तत्र मन्ये पुरा न व्याख्यातम्। जी इच्छादिशक्तित्रय सामरस्यात्मक तत् निरूपयिष्यमाण नयनत्रय नयन त्राणादिधर्मतया नेत्रम् इति भवति नयनत्राणधर्मः। नेत्रम् इत्यस्य यत् नयनत्राणधर्मात् नेत्रम् तो सामरस्यात्मक नेत्रम् अविनाशी परमानंदमयत्वात् च अमृतम् अविद्यमानम् अन्यद् उत्तमं यस्मात् तादृग अनुत्तमम् इत्युच्यते। यद्वीर्यं परमं धाम यत् परामृत रूपी च यत् तत् परमानंदम यदेतत् परमं पदम तदेतत् निष्कलं ज्ञानं विशुद्धं नेत्रमुत्तमम्। इदानीमस्य ग्रन्थस्य अविधानं नेत्रतन्त्रम् इति। तत्र नेत्रतन्त्रम् इत्यस्मिन् नेत्रनाथः तं नेत्रनाथं भजे इति पुरा मङ्गलाचरणेऽपि कल्लटः। नेत्रम् इति कश्चित् चक्षु इति अवयवविशेषः नास्ति। नेत्र इति पदेन साक्षात् तत्र परिभाष्यते किं नेत्रम् इति पदेन किम् अभिप्रेतं नयनत्राणधर्मत्वात्। नयति ये अविद्या यद्वा संसारात् परं पारं नयति अतएव तत्र जन्म जरा मृत्यु इत्यादि दोषात् दोषान् निवारयति, तेभ्यः परित्राणं भवति। अतएव नेत्रम्। तद्वीर्यं यत् तद्वीर्यं परमं धाम परमामृतरूपिणं परमानन्दं यत् परमं पदम् एतत् यत् परमं पदं भवति यत् तदेतत् निष्कलं ज्ञानं। नेत्रं विशुद्धं नेत्रं किं भवति निष्कलं ज्ञानं भवति। विशुद्धं निष्कलं ज्ञानम् उत्तमं नेत्रम् उत्तमम्। प्रागुक्त स्वातंत्र शक्त्यात्मवीर्यं सूर्यादिप्रकाशकृत्वात् परमं धाम चिद्रूपत्वेन अविनाशित्वात् परामृतात्म च यत्तत् तदिति ब्रह्म परमानंद रूपम
यदेतद् इति सदा स्वप्रकाशं बाह्याभ्यन्तर अशेष विश्वप्रतिष्ठानत्वात् परमं प्रकृष्टं पदं धाम। तदेतद् इति तत्शब्देन उक्तपरामर्शरूपिणा स्फुटमिव तत् सर्वत्र परामृष्टभूतं परामृष्टभूत तदधुना स्फुटीकृतम् इति। एतत् सः तत्शब्दः प्रत्यभिज्ञानम् आत्मतत्त्वविषयं दर्शयति। एतत् यत् अस्मिन् श्लोके एतत् पदम् आगतः तदेतत् निष्कलं ज्ञानम्। एतत् इति पदेन किं निर्दिष्टं? प्रत्यभिज्ञानं। प्रत्यभिज्ञानम् आत्मतत्त्वविषयं दर्शयति। एतत् निष्कलं सकलकलाभ्यो निष्क्रान्तम्। कलाभ्यः निष्क्रान्तं, निष्क्रान्ताश्च कलायस्तद् उभयतः अर्थः भवति। निष्कलं सकलकलाभ्यो निष्क्रान्तं, कलातीतः। तत्र कल नाम अवयवत्वम्, अंशांशिभावात् अतीतः। निष्क्रान्ताश्च कला यतः तादृक्। कला संकोचः यस्मात् निर्गताः निष्क्रान्ता तादृक्। विशुद्धं परमाद्वयम् आत्म यज्ञानं विना यत् चित् नेत्रमुच्यते। यज्ञानं विना चित् यज्ञानं विशुद्धं परमाद्वयम् आत्म यज्ञानं चित् तत् नेत्रम् उच्यते। एतावता नेत्रम् इति पदं परिभाषितम्। जी स्पष्टम्? जी जी स्वामी जी। इदानीं वादीय न तु प्रश्नग्रन्थशङ्किता अवरूपगोलकरूपं नित्यानुमेय तेजससाक्षिरूपं वा। सर्वादौ पार्वत्याः यत् प्रश्नं कृतं, नित्य सर्वम् अमयं जलमयं यत् आसीत् तत् तस्मात् अग्निः कथं समुत्पन्ना इति पार्वत्याः प्रश्नम् आसीत्। तत् नेत्रम् इत्यस्य मुख्यो तत्र नेत्रम् इति पदस्य तादृशो अर्थः अत्र नाभिप्रेतम्। तत् नेत्रम् उच्यते, न तु प्रश्नग्रन्थशङ्किता अवरूप जलरूप गोलकरूपं। नेत्रगोलकम् एव तावत् नेत्रं न जलं न भवति। नित्यानुमेय तेजससाक्षिरूपं वा। न तु अवरूप गोलकरूपं भवति, न तु नित्य अनुमेय तत् नेत्रे ज्योतिः भवति, दृक्शक्तिर्भवति। दृक्शक्तिः ज्योतिः स्वरूपा। तादृक् ज्योतिरूपा नित्यम् अनुमेय तेजससाक्षिरूपं वा तन्न भवति। अर्थात् यत् पुरा प्रोक्तं निष्कलं सकलकलाभ्यो निष्क्रान्तं विशुद्धं परमाद्वयम् आत्म यद् ज्ञानम् आत्मनः यत् परमाद्वय आत्मनः यद् ज्ञानं भवति तस्य नाम नेत्रम्। अन्यत् यत् साधारण यत् पार्वत्याः पुरा पृष्टः तत् अवरूपगोलकं यद्वा अनुमेय तेजससाक्षिरूपं तत् नेत्रम् इति पदेन अस्मिन् ग्रन्थसन्दर्भे अस्मिन् नाभिप्रेतम्। जी। यत एवमेतत् मृत्युजित्तेन चाख्यातं सर्वेषां मोक्षदायकम्। अग्रे पठ्यताम्। तत् सिद्धिदं परं देवं सर्वदुःखविमोक्षदम्। तत् नेत्रतत्त्वं कीदृशं? मृत्युजित्तेन च आख्यातं। तेन यत्पुरा निर्गतः कला यस्मात् निर्गतः कलाभ्यः यत् निष्क्रान्तम् इत्यादिवत् यत् कला नाम अवयवात्मकं सावयवं सांशित्वं यद् भवति तेन अतीतं मृत्युः अल्पं भवति। यदल्पं तन्मर्त्यम्। उपनिषदः कथयन्ति यो वै भूमा तत्सुखं यदल्पं तन्मर्त्यं। यदल्पं भवति तन्मृत्युः मर्त्यं भवति। मृत्युजित् तेन चाख्यातम्। तेन नेत्र इति नेत्रनाथः, नेत्रनाथस्य अपरः पर्यायः मृत्युजित्। मृत्युञ्जयः इति साधारण उत्तर अन्यत्र मृत्युञ्जयः इति नाम्ना प्रसिद्धम्। अत्र मृत्युजित् तेन चाख्यातं सर्वेषां मोक्षदायकं। मृत्युजित् सर्वेषां मोक्षः दृष्टार्थे लौकिकेभ्यः व्याधि इत्यादिभ्यः मोचयति मोचकत्वात् और परमार्थे मरणधर्म शरीरादिभ्यः अतीत्य स्वकीये अमृतत्वरूपे नियोजनात् मोक्षं प्रददाति। मोक्षं
ददाति अतैव मोक्षदायकः तत्तत् सिद्धिदं परम देवं सर्वदुःख विमोक्षदम्। परम देवः नेत्रनाथ भगवान मृत्युजित भगवान सिद्धिदम सर्वं सिद्धि अणिमादि सिद्धि यद्वा मोक्ष सिद्धि ददाति सर्व दुःख विमोक्षदम दुःखादिभ्यः मोक्षं मोचयति च एव अर्थे अत्र चकारः तेन चाख्यातं चकारः अवधारणार्थम् तेनेति निष्कलचिदात्मना रूपेण मृत्युजित एतदुक्तम् भावी मृत्युंजय प्रकारा सूत्रणं चैतत् अग्रे मृत्युंजय इत्यस्य अग्रे यत् प्रकारं तत् स्वरूपं निरूपणं यत् भविष्यति तम् उद्दिश्य पुरा यत्र केवलं नामोल्लेखमात्रं कृतं मृत्युजित् एतत् उक्तं सर्वेषां मोक्षदायकम् इत्यनेन नित्यकर्म दीक्षाभिषेककाराः अधिकाराः उपक्षिप्ताः वक्ष्यति च। तो अत्र मोक्षदायकं मोक्षे नित्यकर्म दीक्षा सर्वादौ नित्यकर्मादिषु दीक्षा भवति तदनन्तरं दीक्षायाः अनन्तरं विद्याधिकारः विद्याव्रतं भवति तदनन्तरं समाप्तौ विद्याव्रतस्य समाप्तौ पूर्णाभिषेकः भवति। तो एवं अधिकाराः उपक्षिप्ताः तेषाम् अत्र अनिवार्यता नास्ति। विप्रादि प्राणिनः सर्वे सर्वदोषभयार्दिता येन वै स्मृतिमात्रेण मुच्यन्ते इति। ये कीदृशः असौ मृत्युजित् भट्टारकः मृत्युजित् यत् विप्रादि प्राणिनः विप्रादिः येषां ते प्राणिनः विप्र इति ब्रह्मक्षत्र वैश्य शूद्र संकीर्णादीन् आहत्य सर्वे प्राणिनः सर्वे दोषादिभ्यः भयार्दिताः तेन वै येन वै स्मृतिमात्रेण मुच्यन्ते अतएव मृत्युजित् मोक्षदायकः सर्वेषाम् इत्यनेन च वक्ष्यमाणा पराद्वय व्याप्त्या सर्वस्रोतः प्रसिद्धत्वात् उपासिनां विष्णुआदि सुगतान्ताराधिनां तुल्यैव मोक्षभूः तो मोक्षः यदात्र भवति शास्त्रीयेणैव तु ज्ञानेन समूलस्य तस्य निवृत्तेः मोक्षप्रतियोगी बन्धः कथं भवति अज्ञानं तस्य निवृत्तिर्भवति शास्त्रीयेणैव ज्ञानेन समूलस्य तस्य निवृत्तेः शास्त्रोक्तेन शास्त्राध्ययनपूर्वकं शास्त्रज्ञानं शास्त्रस्य परमं तात्पर्यं निश्चित्य तेन ज्ञानेन गुरुणा उपदिष्टेन महावाक्येन समूलस्य तस्य निवृत्तिर्भवति तेन भवति मोक्षः। किन्तु अत्र आगमिकत्वात् अधिकारादि निर्बन्धः बहु नास्ति। सर्वेषाम् इत्यनेन च वक्ष्यमाण पराद्वय व्याप्ता तत्र यतोहि अद्वयरूपो परमतत्त्वं सर्वत्र व्याप्नोति सर्वं व्याप्नोति सर्वस्रोतः प्रसिद्धः सर्वस्रोतः स्रोतांसि आगमस्य पंचस्रोताः पंचदश और वसुअष्ट चतुष्षष्टि स्रोतानि सन्ति तेषु एभ्यः वैष्णव सुगतादीनाम् अपि अन्तर्भावः कृतः। ये काश्मीरकानां तृगशास्त्रे तन्त्रसारस्य अध्ययनावसरे अस्माभिः पंचस्रोतः पंचदश वस्वष्टक स्रोतान् अर्थात आगमस्य आम्नायाः सन्ति ग्रन्थाः येषां द्वारेण आगमशास्त्रस्य ज्ञानं भवति तन्त्रशास्त्रस्य तत् प्रसिद्धत्वात् तत्तद्देवोपासीनं सर्वस्रोतः वैष्णवादीनामपि ग्रहणं बौद्धानामपि ग्रहणं वैष्णवादीनामपि भवति। धन्वन्तरी अवतारः धन्वन्तरी इत्यादीनाम् उपास्तौ अपि भगवतः मृत्युंजयस्य एव तत्र आराधना भवति। सुगतान्त आराधिनां
ये स्वगत बौद्धादिमन्त्रे दीक्षिताः तेषां बौद्धानामपि मृत्युञ्जयमन्त्रः भवति। तत्र ते भगवन्तं बुद्धं सुगतं मृत्युञ्जयरूपेण ते आराधयन्ति, मृत्युञ्जयरूपेण उपासते। तुल्यैव मोक्ष भूमि इत्यासूत्रितं। सर्वेषां मोक्ष भूमि मोक्षः दुःखात् मोक्षः और आत्यन्तिकः मोक्षः सर्व भवजात भव संसारजात संसार रोगात् एव मोक्षः। तस्मात् सिद्धिदम् इति भावी सिद्ध्यधिकारोपेक्षः। परम देवम् इति द्योतनतो भावी सिद्ध्यधिकारोपेक्षः। अत्र सिद्धि तत् सिद्धिदम् अस्मिन् तन्त्रे अस्मिन् शास्त्रे प्रोक्त रीत्या अधिकारादि मीमांसित अधिकारादि रीत्या सिद्धिदम्। सर्वेषांत्र अधिकारः वर्तते। परम देवम् इति सर्वेषां नाम सर्वस्रोतः, सर्वस्रोतसां सर्वविधानां स्रोतसाम् अपि वैष्णव सुगतादीनाम् अपि अत्र अधिकारः अस्ति इति प्रोक्तं। परम देवम् इति द्योतनाद् द्योतनादि सत्तत्व स्वरूप समावेशः कटाक्षितः। देवं द्योतनादि सतत्व रूप समावेशः कटाक्षितः। द्योतनम् आरभ्य दिवु क्रीडा विजिगीषा इत्यादि द्योतनात् देवः सतत्व स्वरूप समावेशः। अत्र स्वरूप समावेशः भवति। यथा प्रणामाः अत्र स्वरूपे समावेशः भवति, तद्वद् इहापि सत्तत्व स्वरूप समावेशः देवं समावेशः कटाक्षितः। यद वक्ष्यति निमेषोन्मेषमात्रेण यदि चैवोपलभ्यते ततः प्रवृत्ति मुक्तौ पुनर्जन्म न चाप्नुयात्। ये सतत्व स्वरूप समावेशः यदि निमेष उन्मेष मात्रेण अपि लभ्यते, यतो हि यथा अस्माभिः ज्ञानाधिकरण क्षणाभावः किं भवति दृश्योच्छेदे ज्ञानाधिकरण क्षणाभावः, यतो हि ज्ञानाधिकरण क्षणम् अपि आरोपिताकारे वर्तते, तस्य निवृत्तिः कदानीं भवति इति नास्ति प्रासंगिकम्। अतएव यदि निमेषमात्रेण अपि यदि सतत्वस्वरूपसमावेशः उपलभ्यते ततः प्रवृत्तिमुक्तौ सौ तदनन्तरं मुक्तः सन् विमुच्यते, अर्थात् ततः प्रवृत्तिमुक्तौ सौ न पुनर्जन्म चाप्नुयात्, तस्य पुनः जन्म न भवति। अतएव परसत्तानुप्रविष्टानां देहादिप्रमात्रतां विना भावि दुःखा स्पर्शात् अशरीरं वा वसन्तं प्रिये न स्पृशतः। देहादि प्रमात्रतां विना भावि दुःखस्य स्पर्शः न भविष्यति। सर्वदुःख विमोक्षदम्। अतएव सर्वदुःख विमोक्षदम्। सर्वदुःख विमोक्षदम्। ये देहातीतादि अवस्था भवति। अस्माभिः अध्ययना कस्मिंश्चित् तन्त्रे तन्त्रालोके 39तमे आनिके अस्माभिः सप्तमे नादे देहातीतः भवति। अदृश्यं कायं सप्तमे अदृश्यं कायं सप्तमे नादे शरीर मात्रायां शरीरम् अदृश्यं भवति। तदानीं देहाद्यतीतः सन् सर्वदुःखैर्विमुच्यते। सर्वव्याधिहरं देवं सर्वामयहरं शिवम्। दारिद्र्यशमनं नित्यं मृत्युजित् सर्वतोमुखम्। अग्रिम श्लोकार्धं पठ्यताम्। अमोघममलं शान्तं सर्वदं सर्वमोचनं। सूर्यकोटिसहस्राणां बह्नयुत सहस्रशः। यत्तेजसां समं तस्य कलां नार्हति षोडशीम्। सर्वतेजोमयं यस्मात् त्वप्रघृष्यं सुरासुरैः। तेन नेत्राग्निना सर्वं निर्दहामि क्षणात् ध्रुवम्। यत्तेजसा समं तस्य कलां नार्हन्ति षोडशी। जी। सर्वान् विविधान् आधीन आमयाश्चरादिरोगान् षष्ठ पंचदशाधिकार वक्ष्यमाण मंत्रयंत्रादि विचित्र आकारैर हरति। अस्मिन्
पंचदशमे अधिकारे अस्मिन्नेव तन्त्रे तत् रोगादीनां तत् कथं हन्ति मन्त्रयन्त्रादि विचित्राकारैः उपायादिभिः तान् हरति, व्याधीन् हरति। अतश्च शिवं श्रेयो रूपम्। दारिद्र्यशमनम् इति अष्टादशाधिकार वक्ष्यमाण श्रीमहालक्ष्मी यागादि विधिरुक्षिप्तः। अष्टादशमे अध्याये अधिकारे दारिद्र्यशमनम् अपि अस्य विनियोगः दारिद्र्यशमनेऽपि भवति। तत् अग्रे अष्टादशमे अधिकारे महालक्ष्मीया अस्य विस्तारः वर्तते। मृत्युजित् इत्यनेन अष्टमाधिकार उक्तः। परो मृत्युंजय प्रकारः कटाक्षितः। ये मृत्युजित् इत्यनेन अष्टमाधिकारे यत् प्रोक्तं तत्र केवलं मृत्युजित् व्याधिचिकित्सकत्वमेव तावत् न भवति, अन्यत्रापि अनेन अन्यविधापि लाभः भवति। सर्वतोमुखं चिकृत्वा मृत्युजित् इत्यनेन सप्तमाधिकारगत सूक्ष्मध्यानहेतुको मृत्युजित् प्रकारः यथा ध्यानहोमादिजा अपि तत्प्रकारः सूचितः। तो केवलम् अनुष्ठानयन्त्रादिभिरेव नहि किन्तु ध्यानादिभिः होमादिभिः अपि यत् मृत्युञ्जयस्य विविधाः बहुविधा ध्यानं वर्तते, बहुविधानि ध्यानानि सन्ति, तत् अग्रे सूचयिष्यन्ति। यद् वक्ष्यति यदा व्याधिभिराक्रान्तोपमृत्युगतोऽपि वा तदा श्वेतोपचारेण पूज्यं क्षीरघृतेन वा तिलैः क्षीरसमधिभिर्वा होमात् शान्तिः समुष्णते। षष्ठमे अधिकारे 38तमः श्लोकः अस्मिन्नेव ग्रन्थे। तो यदानीं व्याधिभिराक्रान्तः अपमृत्युगतः तदानीं श्वेतोपचारेण भगवान् मृत्युजित् भट्टारकः क्षीरघृतेन अर्थात् श्वेततिलैः श्वेतसमिद्भिः तत्सर्वम् अस्य श्वेतोपचार इति नाम भवति। तेन श्वेतोपचारेण अस्य मृत्युञ्जय भट्टारकस्य अर्चना विधीयते। अमोघममलं शान्तं सर्वदं सर्वमोचनं सूर्यकोटिसहस्राणां वन्ययुतसहस्रशः यत्तेजसा समं तस्य कलां नारयन्ति षोडशी। परमानंद आत्मक पार्यन्तिक फलात्मकत्वात् अमोघम्। ये कीदृशः ये भगवान् मृत्युजित् भट्टारक अमोघः। फलम् यदा सर्वावस्थं द्योतमानत्वात् अमलं सर्वावस्थं द्योतमानत्वात् अमलं। सर्वासु अवस्थासु सततोदितः अपरि तस्य स्वरूपस्य तिरोधानं न तेन अमलं। भेदोपशमात् शान्तं चिन्मात्ररूपं तथापि सर्वदं विश्वनिमात्रसर्गादिकर्तृत्वेऽपि अनुग्रहैकपरत्वात् सर्वमोचनं सर्वमायुर्बलादि ददाति। यद्वक्ष्यति आयुर्बलं यशप्रीतिर्धृतिर्मेधा वपुश्रियः सर्वं प्रवर्तते तस्य भूभृतां राज्यमुत्तमम्। अग्रे षष्ठे अधिकारे भूभृतां ये राज्ञाम् अभिषेकादि प्रकरणं भवति तत्र अस्य अभिषेकेन राज्ञां कीदृशं फलं भवति तदग्रे वक्ष्यति। निस्संज्ञ सूर्यवन्यादीनां तेजसा समं यत्किञ्चित् कल्पनया कल्प्यते तदपि कल्पितत्वादेव तस्य इति कल्पितत्वादेव तस्य अग्रे पठ्यताम्। दिवाकर महाभाग जी जी। कल्पितत्वात् निसंख्य सूर्यवन्यादीनां तेजसां समं यत् किंचित् कल्पनया कल्प्यते तदपि कल्पितत्वादेव तस्येति प्रकृतस्य महाधाम्नः षोडशीम् अपि कलां नार्हति सूक्ष्मतमेनाप्यंशेन न सदृशम्। अकल्पित परप्रमात्रेकरूपत्वात् अप्रधिश्य मनभिभवनीयं सर्वं निर्दहामीति महाप्रलयादौ का तु कथा कालकामयोः ध्रुवं निश्चितम्।
तेनैव च भूयः पुनराप्यायनं प्राकाश्यं चेति कल्पान्तान्ते सर्वविषयं करोमि। का तु कथा क्षीणधातुजन्त्वाप्याय मारुतात् यावृताक्ष्याशः प्रकाशनस्य अनेन चैकविंशाधिकार भावी सृष्ट्याद्युपक्षिप्तम्। किंच तस्मात् परतरं नान्यत् किंचिद् वीर्यं प्रदिश्यते तदेवास्त्रमयं रौद्रमणुसन्तारणं परम्। एतदेव परमं वीर्यं यद् वक्ष्यति। मंत्रकोट्यो यनन्ताश्च व्यक्ता व्यवस्थिताः सर्वास्तासिद्धिदास्तेन आद्यन्त तुटिरोधितः। आद्यन्त अनेन तुटिरोधिता जी मंत्रकूटयः अनन्ताश्च मंत्राणां कूटयः अनन्ता भवन्ति। मंत्रकूट्यः अनन्ताश्च व्यक्ता व्यवस्थितः। तत्र काचन कूटयः व्यक्ताः सन्ति, काचन अव्यक्ताः सन्ति। अनया व्यवस्थया मंत्राणाम् असंख्याका कूटयः भवन्ति। सर्वास्तासिद्धिदाः तेन आद्यन्त तुटिरोधितः। सर्वापि मंत्रकूट्यः आद्यन्त त्रुटि आद्यन्त आदिः अन्तश्च जी आद्यन्त त्रुटिरोधिता। आद्या त्रुटिः अन्त्या त्रुटिः तेन रोधिता तस्य अन्तर्वर्ती तेन सम्पुटीकृता सर्वापि मन्त्रकूटयः सिद्धिदा भवन्ति। जी अनेन चतुर्दश द्वाविंशाधिकारस्थ सर्वमन्त्रोत्तमत्वम् उद्दिष्टम्। अतएव रौद्रम भेदच्छेदी अस्त्रमयम् ज्ञानासिरूपं सदणूनां जीवानां परम एतत् संतारणम् तथा क्षयदं सर्वशत्रूणां शस्त्रं येतत् प्रकीर्तितं सर्वेषामेव भूतानाम् आयुर्युद्धते तदायुधम्। आयुर्धत्ते तदायुधम्। तत् आयुधम् आयुं धत्ते इति आयुधम्। ये आयुधः भवति शस्त्र खड्ग परशु इत्यादि आयुधं नहीं, आयुं धत्ते आयुधम्। आयुधः आयुध शब्दस्य नवीना व्याख्या अत्र सर्वे व्याख्या नेत्र शब्दस्य व्याख्यानं तत्र तदानीं भवान् न आसीत्। एकवारं पुनः अवलोक्यते भवतः। नेत्रम् इति पदेन नयनात् त्राणधर्मात् नेत्रम्। अच्छा धवल नलिन राजति चंद्रमध्ये निषण्णं करधृतवरपाशं साभयं साङ्कुशं च अमृत वपुषमिन्दु क्षीरवर्णं त्रिनेत्रं प्रणमतमसुरवन्द्यं मङ्कुशं पादयन्तं गलदमृतरसार्द्रं चन्दवन्यर्कसूत्रं स्वकरकलितमुद्रा वेदपाशाक्षमालां स्वरजतमुक्ता गौरमीशं नमामि। प्रणमामि। नारायणः परो व्यक्तात् अण्डमव्यक्तसम्भवः अण्डस्यान्ते अन्तस्त्वमे लोकाः सप्तद्वीपा च मेदिनी। ये यः किम् उदितम् आसीत् पाञ्चरात्रे अंशतः साम्यमायाति विष्णुसङ्कल्पजोदिताः त्रैगुण्यं नाम तत्त्वज्ञैः तत् तमः परिकीर्यते साम्यमविद्या च स्वभावो योनिरक्षरम् अयोनिः गुणयोनिश्च इत्याद्यास्त्रैगुण्यवाचकाः।
अवतीर्णानां तेषां कर्म पारवश्यात् पृथिव्याम् अवतरणं पुरास्य ग्रन्थादे तिरोहित स्वरूपाणां चातुरूपं येषां स्वरूपः अर्थात् सर्वतो ये सुदर्शनेस्य उन्मेष निमेषानुकृतिना ये सर्वतः अविद्यया ये जीवाः अविद्ययाः विद्धाः सन्ति आत्मनः सर्वज्ञा सर्वकल्पाः ये सन्ति ते भगवतशक्तिमय्या एवं मन्दतीव्रादिभावया तेषु ये सर्वमन्दतराः सन्ति ते अविद्यया विद्धाः क्लेशमय्या अविद्यया विद्धा वशीकृताः तेषां स्वरूपं तिरोधीयते स्वरूपं स्वरूपस्य तिरोभावः भवति तेन तिरोहितस्वरूपा ते चतुर्विधा भजन्ति ते ब्रह्मक्षत्र इत्यादि भेदाः ये भवन्ति ये स्वमहिमातः प्रच्युताः आत्मानो जीवसंज्ञास्ते बन्धमोक्षो व्रजन्ति ते अन्ये तु आत्मनः नित्यमुक्तस्वभावं जानन्ति आत्मनः पुरा प्रोक्तं कस्मिन् मुक्तानां यत् स्वरूपं तत्त्वज्ञां मुच्यन्ते तत्पदं प्राप्य तत्त्वज्ञां मुच्यन्ते वीतकल्वषः ते विशन्ति नेममध्वानं कालकल्लोलसङ्कुलं कालसङ्कोलकल्लोलसङ्कुलात् अतीत्य ते ते अध्वानं विशन्ति मध्याः और येषु एव ये सर्वतः अविद्यया विद्धाः क्लेशमय्या वशीकृताः ते भवन्ति वर्णाभिमानिनः आश्रमाभिमानिनः ब्राह्मणा क्षत्रिया वैश्या शूद्राः इति भेदतः आत्मानो जीवसंज्ञास्ते बन्धमोक्षो व्रजन्ति तो ते आत्माः नित्यशुद्धबुद्धमुक्ताः सन्नपि ते जीवभावं प्राप्नुवन्ति अणुभावं प्राप्नुवन्ति और तेषामेव बन्धमोक्षकल्पना भवति तेषां कर्मपारवश्यात् पृथिव्याम् अवतरणम् ईदृशानां भवति ये वशीकृताः अविद्यया क्लेशमय्या विद्यया वशीकृता विद्धाः च सन्ति तेषां पृथिव्याम् अवतरणं भवति कीदृशा अवताराः मनवो नाम कूटस्थास्तेषां मुक्ताः समष्टयः क्लेशाशया परामृष्टा सर्वज्ञा सर्वतोमुखा नित्यसिद्ध्या हि भूत्यंशा ते प्रोक्ता भगवन् एतद् द्वेधा भवन्ति ते मनवः ये कूटस्थाः तेषां ते मुक्ताः क्लेशाशय अपरामृष्टाः क्लेशाशयः अविद्या काम कर्म इत्यादि ये पंचक्लेशाः सन्ति तेभ्यः अपरामृष्टाः सर्वज्ञा योगसूत्रे लिखितम् अविद्या अस्मिता रागद्वेषा अभिनिवेशाः ते पंचक्लेशाः अविद्या क्लेशाशय कर्म विपाकैर अपरामृष्टाः पुरुषविशेषः ईश्वरः तो अत्र येभ्यः अपरामृष्टा क्लेशाशय अपरामृष्टा सर्वज्ञा सर्वतोमुखाः ते नित्यसिद्धाः भूति विष्णु या भूतिः विगतध्याये अस्माभिः अधीतं तेषाम् अंशाः ते भगवन्मयाः भवन्ति भगवद्रूपं प्राप्ताः आविर्भावतिरोभावैः स्वस्मिन्नात्मनि नारद आत्मनो वर्तयन्तस्ते वैष्णवा आधिकारिकाः येषां ये आविर्भावतिरो स्वस्मिन् एतेषाम् आविर्भावतिरोभावः भवति आत्मनि वर्तयन्तस्ते ते आत्मनि वर्तमानाः कृतात्मानः भावितात्मानः ते वैष्णवाः आधिकारिकाः भवन्ति आधिकारिकाः नाम ये मैत्रावर्णाभ्यां तदस्य द्वितीयोत्पत्तिः यः अस्माभिः उदाहृतम् आसीत् आधिकारिकादिप्रकरणे अत्र आधिकारिका प्रकरणे अन्येषाम् उद्धारे समर्थाः इत्येव अर्थः ऊहनीयः विष्णो संकल्परूपेण स्थित्वास्मिन् पौरुषे पदे योगेन अवतरन्त्यंशैः स्थानात् स्थानं धरावपि तो ये में पौरुषे पदे स्थित्वापि अस्मिन् विष्णोः संकल्परूपेण स्थित्वा योगेन अवतरन्ति अंशैः योगेन तेषाम् अंशावतारः अपि भवति योगेन अवतरन्ति अंशैः स्थानात् स्थानं धरावति भिन्नेषु स्थानेषु तत्तत् महात्मा यद्वा कश्चित् आवेशावतारः अंशावतार इत्यादि रूपेण
ईदृशानां पृथिव्याम् अवतरणं भवति। तत्र कर्मपारवश्यात् यत् लिखितं, तो तत्र कर्मपारवश्यम् अत्र भवति। कीदृशं कर्मपारवश्यं? विष्णोः सङ्कल्परूपेण तेषाम् आविर्भाव तिरोभावः स्वस्मिन् यद् भवति आत्मनि वर्तमानानां वैष्णवा आधिकारिका वैष्णवानाम् अवतारः भवति, योगेन अवतारः भवति, योगावतारः। यथा भगवान् योगेन अवतरति, योगावतारः अपि भवति। ते योगी रूपेण स्थाने स्थाने स्थानात् स्थानं धरावधि पृथ्वी सम्पूर्णे भूमण्डले तत्तत् स्थानेषु भूरादिलोकेषु येषाम् अवतरणं भवति। तो अवतीर्य इमे मनुकल्पा ये अष्टमनु प्रभृतीनां किमर्थं येषाम् अवतारः भवति? सृष्टायाम् इति कर्मपारवश्यात् यत् लिखितं तत् कर्मपारवश्यम् येषां पारवश्यं नास्ति। ये पौरुषे पदे स्थिताः आधिकारिका वैष्णवाः स्वकीय कर्म पारवश्यात् नहीं, जनानां कर्म पारवश्यात्। अत्र ईदृशी एव संगतिः श्रेष्ठतरा प्रतीयते। सृष्टायां कर्मभूमौ ते मिथुनीभूय मानवान् चतुश्शतं सृजन्त्येते भूयो मानवान्। ते च परिमिता सर्वे विस्तारास्तत्र वक्ष्यते। विस्तारः तत्र वक्ष्यते, विस्तारः तस्य वक्ष्यते। ये कर्मभूमौ सृष्टा ते मिथुनीभूय मानवाः मिथुनीभूय तदनन्तरं मनोः शत्रुता, मनोः पूर्ववर्ती मानसी सृष्टिर्भवति स्म, मनोः अनन्तरं मैथुनी सृष्टिर्भवति। अतएव ते मैथुनीभूय मानवान् चतुःशतसंख्याकान् सृजन्ति भूयो मानवान्। तदनन्तरं ये मानव आवर्तम् एतेषां मानवानां सृष्टिः अपरिमिता भवति, उत्तरोत्तरं वर्धमाना अपरिमिता भवति। अनिरुद्धात् शक्त्युत्पत्तिः। अर्वाचीने पदे तस्मात् पुरुषाद्धि चतुर्युगात् सृष्टा निरुद्धतः शक्तिस्तत् सुदर्शनचोदितात्। सुदर्शनेन प्रेरिता सा सृष्टिः या अनिरुद्धात् सुदर्शनः अनिरुद्धं प्रेरयति। पुरा प्रोक्तं यत् तत्सर्वं सर्वापि शक्तयः सुदर्शनम् आश्रयन्ति। अनिरुद्धतः सृष्टा पुरुषादि चतुर्युगात्, तस्मात् पुरुषादि चतुर्युगात् चतुर्युगं भवति ये मानवानां चतुर्युगम्, अष्टौ मनवः। ततः सृष्टायां मदशक्तौ तु मनवोष्टो महामुने अवतीर्य सुखात् स्थानात् विष्णुसङ्कल्पचोदिताः तिष्ठन्ति कललीभूतास्तस्मिन् शक्तिमये पदे कलौ नाम गुणो नाम तस्या गर्भस्थितं द्वयम्। तो ततः स्वकात् स्थानात् विष्णुसङ्कल्पचोदिताः ते स्वस्थानात् अवतरन्ति और कललरूपेण यद्वा सकलीभूता तत्र न संगतं, सकलीभूत इति पदं समीचीनं। ते सकलीभूताः, सकलीपिण्डीभूताः, अव्यक्तकृताः भूताः तस्मिन् शक्तिमये पदे ते सकलीभूता तिष्ठन्ति। यद्वा कलिलीभूता बुद्बुदायमाना कर्दमादि रूपेण अव्याकृतरूपेण स्थिताः। कालो नाम गुणो नाम तस्या गर्भस्थितं। तस्याः शक्तिमये पदे तस्याः शक्तेः गर्भे पदद्वयं तिष्ठतः, एकः कालः अपरः गुणः। कलन इसमें भी वर्तते न स्वामीजी? कलन शक्ति कलन भागवते कललं बुद्बुदं भवति। बुद्बुदम् इति कलनं कललीभूताः एकः, सकलीभूता अपरः अर्थः। सकलीभूतः इति श्रेष्ठतरः। शक्तितो नियतेरुत्पत्तिः।
तो पुरा कालः भवति, तदनन्तरं गुणः भवति, कालश्च गुणश्च तस्मिन् कललीभूता यद्वा सकलीभूताः तस्मिन् शक्तिमये पदे तिष्ठतः। शक्तितो नियतेरुत्पत्तिः। कालस्य नियतिर्नाम सूक्ष्मः सर्वनियामकः। उदेति प्रथमं शक्तिर्विष्णुसङ्कल्पचोदितः। काल इत्यस्मात् नियतिः, काल नियतिः भवति, काल इत्यस्मात् नियतिः, नियतं यत् नियतं भवति संकोचः। तो तत्र वैष्णवेषु अस्य क्रमः भिन्नं भवति। कालस्य नियतिर्नाम कालस्य या नियतिः भवति, कस्मिन् काले किं भवितव्यं, कदानीं कालेन यद् नियतं तस्य सूक्ष्मरूपा सर्वनियामिका काचित् शक्तिः भवति। सा शक्तिः सर्वादौ उत्पद्यते। मनवो अवतरन्त्यत्र ते सुदर्शनचोदिताः। यस्य स्याद् यादृशं रूपं यत्करं यत् स्वभावकं सुदर्शन प्रभावस्तं तन्नियम तत्तत् नियम भावितम्। तो ये मनूनां तत्र स्थितिः। मनवो अवतरन्त्यत्र ते सुदर्शनचोदिताः। तस्मिन् सर्वादौ विष्णुसङ्कल्पेन प्रेरिताः कालस्य नेतिर्नाम सूक्ष्मशक्तिः उदैति। तदनन्तरं तस्मिन् काले, तस्मिन् तर्ह्येव काले, कस्मिन् काले कस्मिन् युगे कः मनुः भविष्यति इति सर्वं पूर्वनिश्चितं भवति। 14 मनवः सन्ति। 14 मनुषु कस्मिन् काले कस्य अनन्तरं कः रुद्रसावर्णी, ब्रह्मसावर्णी, सूर्यसावर्णी, तत्सर्वं नियतम् एव। तत्सर्वं काले पूर्वमेव नियमितं वर्तते। तस्यैव नियतिः इति नाम। सुदर्शन प्रभावस्थं तत्तत् नियम भावितं। कालस्य पावनं रूपं यत्तु तत्कलनात्मकम् उदेति नियतेः सोऽथ कालः संकल्पचोदितः। कालश्च संकल्पेनैव समुत्पन्नः। अधिसंवत्सरो अजायत इत् अस्मिन् अवभृत किं सूक्तं वर्तते, अगमर्षणे। अधिसंवत्सरो अजायत, अधिसंवत्सरो अजायत, ऋतञ्च सत्यञ्च विहितः तपसोऽध्यजायत, ततो रात्र्यजायत, समुद्रो नवः जायत। ये संवत्सरः संवत्सर एव भवति। किं नाम, कालस्य वाचनं रूपं। कालस्य ये पावनम् अत्र संगतं नास्ति, वाचनम् इति पदं श्रेष्ठतरं प्रतीयते। कालस्य वाचनं रूपं यत्तु तत्कलनात्मकं। कालस्य कलनात्मकं यत् वाचनं रूपं यद्वा पाचनं रूपं, कालः पचति इति वार्ता। तस्य कलनात्मकं यद् रूपं भवति तत् यदुदैति नियतेः सोऽथ कालः संकल्पचोदितः। स च कालः संकल्पेन यथा कालो नाम गुणो तस्य यत् पुरा आसीत् तदनं कालस्य नियतिः शक्तिः उत्पद्यते। तो नियतिः स कालश्च स्वतः संकल्पेन उत्पन्नः। तत्र मनूनां स्थितिः। तस्मिन् काले मनूनां स्थितिर्भवति। कालपरिच्छेद्ये मनूनां कालपरिच्छेद्यत्वं प्रसिद्धं पुराणादिषु। नियतेर्मनवोऽप्यत्र काले ह्यवतरन्ति ते कालस्य कलयति एको विष्णुसङ्कल्पचोदितः। कलयति अखिलं काल्यं नदीकूलं यथा रयः। रयः सिकता हिन्द्यां किं लिखितं? नियतेः मनसो वापि अत्र काले ह्यवतरन्ति ते। नियतेः मनसः वापि अत्र ते नाम ये मनवः काले अवतरन्ति। इदानीं यस्य मनोः कालं भवति तदानीं तस्य अवतारः भवति। कालः स कलयति एको, स एव कालः तान् कलयति, अर्थात् तेषां ते काले प्रविलीयन्ते। पुनः यस्य मनोः समयः भवति स कालः, सः उत्पद्यते, अवतरति।
कलयति अखिलं काल्यं काल्यं नदी रयः हा। रयः नदी इति अर्थः। यस्य हिन्द्याम् अर्थः किं किं कृतं इति कोशे रयः जम्बूकं जब प्रति रचयति रयं तोयमादाय गच्छेत् इति मेघदूतस्य। अच्छा हिंद्यां नियत से उत्पन्न उसी काल में मन लोग अवतरित होते हैं। हाँ। विष्णु के संकल्प से प्रेरित वही एक काल अखिल ब्रह्मांड को खा जाता है। जिस प्रकार जल का वेग नदी के किनारे को नष्ट करता है। रयः हमने पहले तटं रयः तीरं तटं यथा जलस्य वेगेन तस्य तटः नश्यति एवमेव कालः सर्वं विश्वं कलयति नाशयति कालात् क्रमेण गुणमय रूपोत्पत्तिः पठ्यतां कालात् क्रमेण गुणमय रूपोत्पत्तिः यत्तद् गुणमयं रूपं शक्ते पूर्वं समीरितं सोपानक्रमतः कालात् तद्गौणं यज्यते वपुः। तत्र प्रथमं सत्त्वोत्पत्तिः यद् गुणमयं रूपं शक्तेः यत् पूर्वं गुणमयं रूपं प्रोक्तं शक्तिः गर्भस्थितम् एकः कालः भवति द्वितीयः गुणः भवति तो शक्तेः यत् गुणमयं रूपं प्रोक्तं तत् सोपानक्रमतः कालात् तद् गौणं यज्यते बहु कालात् सोपानक्रमतः यत् कालात् गुणः कालात् सोपानक्रमतः सोपानक्रमः भवति सोपानात् सोपान आरोहः भवति तद्वत् सोपानक्रमतः कालात् तद् गौणं यज्यते वपुः सोपानक्रमतः गुणमयं शरीरं कालात् गौणं यज्यते अर्थात् कालस्य अधीनं भूत्वा तस्मात् ये गुणानाम् उत्पत्तिर्भवति। तत्र प्रथमं सत्त्वोत्पत्तिः सत्त्वं तत्र लघुस्वच्छं गुणरूपमनामयं प्रथमं यज्यते कालान् मनवोपतरन्त्यतः। यस्य वर्णनं जातं 50तमे काले मनवः काले अवतरन्ति तो कालात् मनवः कथम अवतरन्ति काले कथम अवतरन्ति यतो हि कालात् गौणं त्रिगुणात् गुणमयं वपुः यज्यते तत्र गुणमये वपुषि सर्वादौ सत्त्वस्य व्युत्पत्तिः सतो गुणस्य व्युत्पत्तिर्भवति कीदृशः सत्त्वं तत्र लघुः गुरुत्वादिरहितः स्वच्छं स्पष्टं गुणरूपम् अनामयं तत्र दुःखरोगादिकं न भवन्ति काले तस्मिन् प्रथमं यज्यते कालात् मनवो अवतरन्त्यतः कालात् सतोगुणम् आविर्भवति सतोगुणे तस्मिन् मनवः मनूनाम् अवतारः भवति अनिरुद्ध्य वैष्णवमूर्त्या तस्याधिष्ठानम् अनिरुद्धि ततो मूर्तिः स्वसंकल्प प्रचोदिता अधितिष्ठति सत्त्वं विष्णुनामैव नामभाक्। तदनन्तरं स्वसंकल्पपूरिता भवति स्वसंकल्पेनैव प्रेरिता स्वसंकल्पेनैव प्रेरिता केनचित् अन्येन अन्यसंकल्पेन न प्रेरिता स्वसंकल्पेनैव वैष्णवसंकल्पात् यत्पुरा किं प्रोक्तं विष्णुसंकल्पचोदिताः विष्णुसंकल्पचोदिताः भगवान् स्वयम् अनिरुद्धिं मूर्तिं गृह्णाति अधितिष्ठति तत् सत्त्वं विष्णुनामैव अनिरुद्धस्य स्वसंकल्पचोदिता मूर्तिः सत्त्वप्रधाना सत्त्वमूर्तिः भवति अनिरुद्धम् ततएव तस्य सुखरूपत्वं स्वच्छत्वं च सत्त्वात् रजो गुणोत्पत्तिः तदेतत् सकलं स्वच्छं सुखमासीदनाकुलम् अन्तस्थमनुकं सत्त्वमन्तस्थाचिद्गुणं मुने विष्णुनाधिष्ठितं तस्मात् विष्णुसंकल्पचोदितात्
रजो नाम गुणसत्त्वात् तस्मादाविर्भवत्यलम्। रजोगुण। तस्मात् सुखमासी तदेतत् सकलं यदानीं सत्त्वप्रधानम् आसीत् तदानीं सकलं स्वच्छं सुखं आसीनः संपूर्णं जगत् सुखं स्थितः अंतस्थम अनुगम सत्वम अंतस्थ अचित गुणम मुने तदंतरम तस्य अनुगम अभ्यंतरे सतो गुणस्य यत् अचित गुणम आसीत् किंचित जडत्वम आसीत् विष्णुना अधिष्ठितं यत् जडत्वम आसीत् तस्मात् विष्णु संकल्प तस्मात् अचित गुणात् विष्णु संकल्प चोदितात् रजो नाम गुणः आविर्भूत। तत्र मनूनां स्थितिः मनमोवतरन्त्यत्र सत्त्वात् संकल्पचोदिताः तस्य अनिरुद्धाधिष्ठित ब्रह्मरूपत्वम् ब्राह्मी संकल्पचोदिता मनवो अवतरन्ति। अत्र ये केवलं सत्त्वात् सतो गुणे मनूनां स्थितिः अनिरुद्ध अधिष्ठित ब्रह्मरूपत्वम्। इदानीं ये रजो नाम गुण सत्त्वात् यत् प्रोक्तं तस्य वर्तमानम् अग्रे वक्ष्यति। ब्राह्मी मूर्तिर्गुणं तं चाप्यनुरुद्धात् अनुरुध्यधिष्ठते तदेतत् दुःखं शाश्वत रजः शाश्वत प्रवृत्तिमत् लोलीभूतमिदं तच्च विश्वमन्तस्थितम्। रजो तस्मात् तस्य अनिरुद्धाधिष्ठित ब्रह्मरूपत्वं तस्याः अर्थात् रजोगुणस्य सतो विशुद्ध सत्त्वगुणस्य ब्राह्मी मूर्तिगुणं तं च चापि अनिरुद्धि अधितिष्ठति अनिरुध्यधितिष्ठति। अस्य विच्छेदः कथं भविष्यति? ब्राह्मी मूर्तिः गुणं तं च तं गुणं रजोगुणं अनुरुद्धाधिष्ठितं यत् रजोगुणं भवति तस्मात् ब्राह्मी मूर्तिः आविर्भवति। सरस्वती ब्राह्मी तदेतद् प्रचलं दुःखं रजोगुण प्रभा रजसः ब्रह्मा रजोगुणः मन्यते सृष्टि हेतुत्वात्। रजोगुणं कीदृशः रजोगुणः प्रचलं चञ्चलं दुःखं रजः शाश्वत प्रवृत्तिमत् कर्मसु रजा कर्मणि बध्नाति किमासीत् कर्मसंगेन चानघः दुःखसंगेन बध्नाति कर्मसंगेन चानघः। गीतायां रजोगुणः एवं परिभाषितः। तो प्रचलं दुःखं रजः शाश्वत प्रवृत्तिमत् लोलीभूतमिदं तच्च तत्सर्वम् ऐकलोल्यं भवति मिश्रणं भवति तच्च विश्वम् अन्तःस्थितं तदा तच्च विश्वे विश्वं व्याप्नोति। अस्य हिंदी किं वर्तते? लोलीभूत उनका अनिरुद्धाधिष्ठित ब्रह्म रूपत्व एवं रुद्र रूपत्व इस कारण उसके अंतः में स्थित सारा जगत ही चंचल रहता है। अच्छा लोलीभूतं तच्च तर्हि एव विश्वस्य अनिरुद्ध ब्रह्मणः हृदये रजोगुणात्मकस्य अभ्यन्तरे स्थितं जगत् अपि लोलीभूतं वस्तुगत्या। यतोहि रजोगुणस्य लक्षणम् एतत् दुःखं रजः शाश्वत कर्मसु प्रवृत्तिः चञ्चलत्वम्। अनेन रजोगुणे स्थित्या अन्तःस्थितं विश्वम् अपि तादृशम् एव भवति। ब्रह्मणाधिष्ठितात् तस्मात् अन्तस्थं मनुकान् मुनेः संकल्पचोदितं विष्णोः तमो नाम गुणो भवते। तमोगुणस्य रजसः व्युत्पत्ति कथं भवति? ब्रह्मणा अधिष्ठितात् तस्मात् अन्तस्थं मनुगात् संकल्पचोदितं विष्णोः तमो नाम गुणो अभवत्। ब्रह्मणाधिष्ठितात् रजोगुणात् तमोगुणस्य उत्पत्तिरभूत्। तत्र मनो स्थितिः मनमोऽवतरन्यत्र तेषु दर्शनचोदिताः तस्य अस्मिन्नपि मनूनाम् उत्पत्तिरभवत् तमोगुणे।
तस्यानिरुद्धाधिष्ठित अवतार रूपत्वम् हाँ जी। रुद्रो नाम गुणस्तं च अपि अनिरुद्ध्य तिष्ठति। अतस्तस्य अनिरुद्धाधिष्ठित रूपं तस्य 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 नाम तमोगुणस्य अपि अनिरुद्ध अधिष्ठितत्वम् तत् कीदृशं गुरुविष्टम्भनं स्तम्भनं विप्रकृष्टम्भनं शश्वतमोहनं च प्रवृत्तिमत्। ये तमसः यत् किमपि तमः गुरुः अर्थात् गुरुः आलस्यं विष्टम्भनम् अवस्तम्भः मोहनं व्यामोह कर्तुम् अज्ञानाकारकम् अप्रवृत्तिमत् कर्मसु प्रवृत्तिरभावः तत्तमो नाम भणितं गुणसागरपारगैः। गुणानां सागरस्य ये पारं गताः त्रिगुणातीतैरेव महात्मभिः गुणः कीदृशः इति ज्ञापयितुं शक्यते। ये स्वयं गुणेषु वर्धमानाः तेभ्यः गुणानां यथार्थरूपं ज्ञातुं न शक्यते। अत एव गुणसागरपारगैः तमो नाम भणितम्। तमः किं भवति? अंशतो गुणत्रय साम्य विष्टम्भनमालस्य अंश सुदर्शनमयेनैव संकल्पेनात्र वै हरेः चोद्यमाने सृष्ट्यर्थं पूर्णं गुणयगं तदा अंशतः साम्यमायाति विष्णुसङ्कल्पचोदितं त्रैगुण्यं नाम तत्त्वज्ञैः तत्तमः परिगीयते। अंशतो गुणत्रय साम्यापत्तिः। त्रैगुण्ये अंशतः त्रिसृषु कश्चित् साम्यम् अपि भवति। सुदर्शनमयेनैव संकल्पेन अत्र वै हरि। यतो हि त्रिसॄणाम् उत्पत्तिः कुतस्मात् भवति? संकल्पात्। सुदर्शनमयेन संकल्पेन उत्पत्तिर्भवति। चोद्यमानेऽपि सृष्टितं पूर्णं गुणयुगं तदा। तो सृष्ट्यर्थम् अपि रज इत्यादीनां प्रेरकत्वे प्रेरिते सति एव एतेषां संकल्पेन एव एतेषां तत्तत् कर्म सम्बन्धात् येषां स्फूर्जकत्वं येषां चोदना अर्थात् प्रेरणा भवति। अंशतः साम्यमायाति विष्णुसङ्कल्पजोदितं। तो विष्णुसङ्कल्प सामान्यात् और कर्मसु तत्तत् कर्म सम्बन्धात् येषु साम्यता भवति। साम्यापत्तिः तस्यैव प्रकृतित्वं। त्रिगुणानां साम्यावस्था एव प्रकृति। त्रिगुणानां या साम्यावस्था अत्र परिभाषितं तस्य एव नाम प्रकृतित्वं। त्रैगुण्यं नाम तत्त्वज्ञैः तत्तमः परिगीयते। त्रैगुण्यं तमः भवति। गुणसाम्यम् अविद्या च स्वभावो योनिरक्षरम् अयोनिर्निर्गुणयोनिश्च इत्याद्याः त्रैगुण्यवाचकाः। त्रैगुण्यं नाम तमः अंधकारः और गुणसाम्यम् अविद्या च अस्यैव प्रकृतिः इत्यस्य पर्यायाः किं सन्ति? गुणसाम्यम् एकः, द्वितीया अविद्या, तृतीय स्वभावः, चतुर्थः अक्षरयोनिः, पंचमः निर्गुणयोनिः और योनिश्च इत्याद्या त्रैगुण्यवाचकाः शब्दाः। अर्थात त्रिगुणेभ्यः अतीतः यत्र त्रैगुण्यं तमः और गुणत्रयातीतः अयोनिः निर्गुणः गुणयोनिः इत्यादिवत् ये त्रैगुण्यवाचकाः सन्ति। अर्थात प्रकृतिपर्यायाः और त्रैगुण्यवाचक प्रकृति त्रैगुण्यम और त्रिगुणातीतत्वम् अयोनिः गुणयोनिः इत्यादि। शुद्धेतरसृष्टिवर्णनं नाम षष्ठोऽध्यायः। इदानीं शुद्धेतरसृष्टिवर्णनं नाम षष्ठोऽध्यायः। अष्टमेऽपि अध्याये सप्तमेऽपि शुद्धेतरसृष्टिः वर्तते इत्येव उपब्रह्मणं वर्तते। तत् श्वः अध्येष्यामः।
ओम प्रणमामि नारायण प्रणमामि नारायण। प्रणम्यन्ते स्वामी जी। नारायण। नमो नारायण सर।